भविष्यपुराणम् उत्तरपर्व नवतितमोऽध्यायः अनङ्गत्रयोदशी व्रत माहात्म्यवर्णनम्। युधिष्ठिर उवाच भगवन् भूत भव्येश संसारार्णवतारक व्रतं कथय किञ्चिन्मे रूपसौभाग्यदायकम्। श्रीकृष्ण उवाच किं कृतैर्बहुभिः पार्थ व्रतैरुन्मत्तचेष्टितैः कायक्लेशकरैः क्रूरैः असारैः फलसाधनैः वरमेकापि वरदा कृतानङ्गत्रयोदशी प्रसिद्धिं समनुप्राप्ता मर्त्ये कामप्रदायिनी सौभाग्यारोग्यजयदा सर्वातङ्कनिवारिणी सर्वदुष्टोपशमनी सर्वमङ्गलवर्धनी शृणुष्वता महाबाहो कथयामि सविस्तरं पुरादग्धेन कामेन त्रिनेत्रनयनाग्निना भस्मीभूतेन लोकानां संकल्पिता पुराणघ अनङ्गेन कथा ह्येषा तेनानङ्गत्रयोदशी हेमन्ते समनुप्राप्ते मासि मार्गशिरे शुभे शुक्लपक्षे त्रयोदश्यां सोपवासो जितेन्द्रियः स्नानं नद्यां तडागे च गृहे वा नियतात्मवान् कृत्वा समभ्यर्च्य विभुं विधिना शशिशेखरम् धूपदीपैः स नैवेद्यैः पुष्पैः कालोद्भवैस्तथा शम्भुनामान्यथोच्चार्य होमकार्यस्ति लक्षतैः अनङ्गनाम्ना सम्पूज्य मधुप्राश्य स्वपेन्निशि नैवेद्यैर्मधुरैर्दिव्यैः स्वस्वादैर्घृतपाचितैः धूपं सुगन्धिं दद्याच्च रक्तपुष्पैस्तु पूजनम् रम्भातुल्या भवेत् सा तु रूपयौवनशालिनी मधुवत्स्यात् स मधुरः कामरूपधरस्तथा दशानामश्वमेधानां फलं प्राप्नोति मानवः पुष्यमासस्य चैवोक्तं चन्दनं प्राशयन्निशि योगेश्वरं तु सम्पूज्य मालती कुसुमैः शुभैः नैवेद्यं घृतपूराश्च दमशान्तास्तु ताः स्त्रियः सौम्यशीतसुगन्धाश्च चन्दनप्राशनोद्भवैः राजसूयस्य यज्ञस्य फलं प्राप्नोत्यनुत्तमम् माघे नटेश्वरं नाम पूजयेत् पङ्कजेन तो नैवेद्यं क्षीरखण्डाद्यैर्मौक्तिकं प्राशयेन्निशि बहुपुत्रा भवेत् सा तु धनं सौभाग्यमुत्तमम् मुक्ताचूर्णनिभैर्नेत्रैर्यद्वा स्यात् तद्वदेव हि गौरीतुल्य भवेत् सा तु कोमलाङ्गी प्रजायते तप्तजाम्बूनदाभासो भवेद्दिव्यतनुर्महान् गोमेधस्य सहस्रस्य फलं प्राप्नोति मानवः
फाल्गुने मासी सम्पूज्य देवदेवं हरेश्वरं कर्णिकारस्य पुष्पाणि नैवेद्ये बीजपूरकम्। कंकोलं प्राशयेद्रात्रौ सौन्दर्यमतुलं लभेत्। चैत्रे सुरोपकं नाम पूजयेद्दमनेन तो। नैवेद्यं धूपकं दद्यात् घृतखण्डविपाचितं। कर्पूरं प्राशयेद्रात्रौ सौभाग्यं महदाप्नुयात्। चन्द्रश्च चन्द्रकान्तिश्च चन्द्रवर्त्य हरावृते। नरमेधस्य यज्ञस्य फलं प्राप्नोति शोभनम्। वैशाखे च महारूपं पुष्पैर्नवमालिकार्चनम्। कारम्बकैस्तु नैवेद्यं दातव्यं चाति शोभनम्। जातिफलं तु सम्प्राश्य जातिमाप्नोत्यनुत्तमाम्। सफलास्तस्य सर्वाशां भवन्ति भुवि भारत। गोसहस्रफलं प्राप्य ब्रह्मलोके महीयते। ज्येष्ठे मासे तु प्रद्युम्नं पूजयेन्मल्लिकासुमैः। नैवेद्यं खण्डवर्तिं च लवङ्गं प्राशयेन्निशि। ज्येष्ठं पदमवाप्नोति तथा लक्ष्मीं जनार्दनात्। सर्वसौख्यसमुपेतः स्थित्वा भुवि शतं समाः। वाजपेयस्य यज्ञस्य शतमष्टगुणोत्तरम्। आषाढे चैव सम्प्राप्ते उमाभर्तारमर्चयेत्। पुष्पधूपादिनैवेद्यैः प्राश्नीयाच्च तिलोदकम्। तिलोत्तमा रूपधरा सुखी स्याच्चरदशतम्। श्रावणे उमापतिं नाम तिलपुष्पैस्तु पूजयेत्। नैवेद्यं लड्डुकान् दद्यात् कृष्णांश्च प्राशयेत्तिलान्। पौण्डरीकस्य यज्ञस्य फलं प्राप्नोत्यनाकुलम्। तदन्ते राजराजस्याच्चतुर्पक्षक्षयङ्करः। सद्यो जातं भाद्रपदे पूज्य कुङ्कुमकेशरैः। नैवेद्यं सोलिकां दद्यात् प्राशयेत् अघोरं निशि। अघोरं प्राशयित्वा तु गुरुर्भवति भूतले। पुत्रपौत्रैः परिवृतो भुक्त्वा भोगान् मनोनुगान्। उक्तयज्ञफलं प्राप्य विष्णुलोके महीयते। त्रिदशाधिपतिम् अश्वयुजि पूज्य सिन्दूरकव्रजैः। स्वर्णादिकं तु सम्प्राप्य स्वर्णवर्णप्रजायते। रूपवान् सुभगो वाग्मी भुक्त्वा भोगान् महीतले। सुवर्णकोटिदानस्य फलं प्राप्नोति मानवः। विश्वेश्वरं कार्तिके तु सर्वपुष्पैस्तु पूजयेत्। दमनस्य फलं प्राश्य दमनेन पुमान् भवेत्। दमनोन्मादकर्ता च सर्वस्य जगतः प्रभुः। भवेत् भुज बलोपेतस्ततः शिवपुरं व्रजेत्। एवं संवत्सरस्यान्ते पारितेऽस्मिन् व्रतोत्तमे। यत्कर्तव्यं तदधुना श्रूयतां कुरु नन्दन।
व्रते विघ्नो यदाच स्यात् अशक्त्या सूतकेन वा उपोष्यमेवोपवसेत् तदा द्रुमः पुनः। पूर्वोक्तमेवं निर्वर्त्य सुवर्णं कारयेच्छिवं ताम्रपात्रे तु संस्थाप्य कलशोपरि विन्यसेत्। शुक्लवस्त्रेण सञ्चाद्य पुष्पनैवेद्यपूजितं ब्राह्मणाय प्रदातव्यं शिवभक्ताय सुव्रत। शक्तिमान् शयनं दद्यात् गांसवत्सां पयस्विनीं चत्रपानत् प्रदातव्यं कलशासोदकास्तथा। शान्ताश्च केचिद् इच्छन्ति शक्त्या दद्याच्च दक्षिणां पञ्चामृतेन स्नानं च तस्मिन्नहनि कारयेत्। देवदेवस्य राजेन्द्र पुष्पदीपान्न संयुतं भोजनं च यथाशक्त्या षड्रसं मधुरोत्तरम् प्रदद्याच्छिव भक्तेभ्यो विशुद्धेनान्तरात्मना। एवं निर्वर्त्य विधिवत् कृतकृत्य पुमान् भवेत्। नारी वा भरतश्रेष्ठ कुमारी वा यथव्रता पारिते तो व्रते पश्चात् कुर्याच्च सुमहोत्सवम्। अनेन विधिना क्रियात् यस्त्वनङ्गत्रयोदशीं स राज्यं निहतामित्रं कीर्तिमायुर्यशोबलम्। सौभाग्यं महदाप्नोति यावज्जन्म शतं नृप ततो निर्वाणमायाति शिवलोकं च गच्छति। कामेन या किल पुरा समुपोषितासि शुभ्रातिथिस्त्रिदशमी सुशुभाङ्गहेतोः तां प्राशनैरुदितनाम युक्तैरुपेत कृत्वा प्रयाति परमं पदमिन्दुमौलेः। कृत्वा प्रयाति परमं पदमिन्दुमौलेः। इति श्रीभविष्ये महापुराण उत्तरपर्वण्य अनङ्गत्रयोदशी व्रतवर्णनं नाम 90तमोऽध्यायः।